ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते भावकर्मतिङ्प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य द्वितीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अत्र आदौ तावत् अस्माभिः स्यसि च सीयुटतासिषु भावकर्मणोरुपदेशे जनग्रहदृशां वा चिण्वदिष्टा इति इदं सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। उपदेशे योच् तदन्तानां हनादीनां च चिणि इव अङ्गकार्यं वा स्यात्। स्यादिषु परेषु भावकर्मणोः गम्यमानयोः स्यादीनाम् इडागमश्च इति अर्थः अस्माभिः अस्य सूत्रस्य दृष्टः। ततः तत्रोक्तम् अयम् इट् चिण्वद्भावसंनियोगशिष्टत्वात् तदभावेन इति पठितं। नाम यस्मिन् पक्षे तत्र चिण्वद्भावः नास्ति तस्मिन् पक्षे अयम् इट् अपि न भवति। चिण्वद्भावपक्षे एव अयम् इट् भवति। ततः उक्तम् इह आर्धधातुके इति अधिकृतं सीयुटः विशेषणं नेतरेषाम् अव्यभिचारात्। नाम अन्येषां तु आर्धधातुकत्वं भवत्येव, परन्तु सीयुट् तादृशः वर्तते यः आर्धधातुकसंज्ञामपि भजते सार्वधातुकसंज्ञामपि भजते। अतः आशीलिङ्गकारे यदा अस्य आर्धधातुकत्वं भवति तदैव प्रकृते चिण्वद्भावः भवेत्, इडागमश्च भवेत् इति एतदर्थं विशिष्टस्तत्र अत्र अनुवृत्तिग्रहः कृतः। नाम अनुवृत्तेः ग्रहणं कृतम्। ततः अग्रे उक्तं चिण्वद्भावाद् वृद्धिः इति। नाम लुडादिषु रूपाणि साधितानि खलु। चिण्वद्भावः क्रियते, ततः वृद्धिः भवति। अपि च उक्तं नित्यश्चायं वल्निमित्तो विघाति इति। नाम तत्र वलं निमित्तीकृत्य वला आर्धधातुकस्य इडवलादेः इत्यनेन यः इड् विधीयते तस्य इटः विघाति भवति, नाम नित्यतया भवति। अयं चिण्वद्भावः इति अर्थः। वल्निमित्तस्य इटः विघाती भवति इति भावः, नित्यतया प्रवर्तते इति भावः। ततः भाविता भविता, भाविष्यते भविष्यते, भूयताम् अभूयता भूयेत, भाविशिष्टा भविशिष्टा इति इमानि उदाहरणानि क्रमशः अस्माभिः अत्र साधितानि। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः पठितं चिण्भावकर्मणोः इति। तस्य अर्थः दृष्टः। चिलेश्चिण् स्यात् भावकर्मवाचिनि तषद्बुद्धे परे इति। अभावी अभावयिष्यत अभाविष्यत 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 अभविष्यत इति लृङि अपि रूपाणि दृष्टानि। अभावी इत्यत्र तु तद् चिलेः चिण् विधानं कृतं। ततः चिणो लुक् इत्यनेन त इत्येतस्य लुक् कृतः। वृद्ध्यादिकं कृत्वा अभावी इति लुङि रूपं साधितं। प्रतिलकारमत्र एकैकमेव रूपम् इति वयं जानीमः, यतः अयं भावविषयः। भावः नाम क्रिया।
तत्रापि भावो भावना उत्पादना क्रिया इति तत्र उक्तम्। ततः तत्र कर्मणि लकारस्य पक्षे अपि रूपाणि अस्माभिः निर्मातुम् आरब्धानि। तत्र मूले उक्तं तिङोक्तत्वात् कर्मणि न द्वितीया अपि तु तृतीया एव कर्मणि प्रथमा एव भवति। तस्य उदाहरणमपि प्रदत्तम्। अनुभूयते आनन्दश्चैत्रेण त्वया मया च इति मूले एतावान् भागः पठितः। गतपाठस्य अन्ते व्याख्यायाः भागः, व्याख्यापङ्क्तयः इत्थमासन्। गतपाठस्य अन्ते अभावी इति चिलेश्चिणि कृते चिणोलुकि इति तशब्दस्य लोपः चिणुविधौ तशब्दे किम् अभाविषाताम् अथ अनुपूर्वाद् भूधातोः उपभोगार्थकात् सकर्मकात् कर्मणि लकारे विशेषमाः तिङोक्तत्वादिति कर्तुः तु अनविहितत्वात् तृतीयैवेति भावः तदा अनुभूयते आनन्दश्चैत्रेण त्वया मया चेति इहानन्दस्य तिङाभिहितत्वात् प्रथमेति भावः इति तत्र एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गतपाठे पठितः। अयम् अस्माकं क्रमे द्वितीयः पाठः तिङन्ते भावकर्मतिङ्प्रकरणस्य प्रवृत्तः। अधुना तावत् अस्मत्क्रमे भावकर्मतिङ्प्रकरणस्यास्य तत्र तृतीयः पाठः आरब्धः भवति। गतपाठः द्वितीयः पाठः, अधुना तावत् तृतीयः पाठः अत्र आरब्धो भवति। तत्र अग्रे पश्यामः का चर्चा वर्तते, के विशेषाः वर्तन्ते। मूले कथयति अनुभूयेते अनुभूयन्ते। नाम अस्माभिः गतपाठे अनुभूयते एकवचने पठितं खलु, द्विवचने अनुभूयेते इति भवति। व्याख्याता कथयति युष्मदस्मदुपात्तयोः कर्त्रोः तु अनभिहितत्वात् तृतीया। एवं खलु, नाम तत्र उक्तं खलु अनुभूयते आनन्दश्चैत्रेण त्वया मया च। तत्र त्वया इत्यत्र युष्मच्छब्दः वर्तते खलु, मया इत्यत्र अस्मच्छब्दः वर्तते। तद्विषये इदमुच्यमानं वर्तते। किं युष्मदस्मद् उपात्तयोः, नाम युष्मद् अस्मद् इति आभ्यां शब्दाभ्याम् उपात्तयोः कर्त्रोः तु अनभिहितत्वात् तृतीया भवति। चैत्रेण इत्यत्र तृतीया अस्ति एव। अग्रे अनुभूयेते नाम लटि कर्मणि लटि प्रथमपुरुषस्य द्विवचने व्याख्याता पूरयति सुखदुःखे इति शेषः। अत्र एवं रीत्या कर्मपदं स्वीकर्तव्यम्। एवं खलु, सुखदुःखे मया त्वया चैत्रेण वा देवदत्तेन वा अनुभूयेते अनुभूयन्ते इति तत्र व्याख्याता पूरयति। मूले बहुवचनस्य रूपम् उक्तं खलु अनुभूयन्ते, तत्र व्याख्याता किं कथयति सुखानि, नाम कर्मपदं योजयित्वा वाक्यसम्पूर्तिं करोति इत्यर्थः। सुखानि इति कथयति। समीचीनं। सुखानि इति शेषः, नाम त्वया मया चैत्रेण वा सुखानि अनुभूयन्ते इति। समीचीनं। ततः अग्रे मूले मध्यमपुरुषस्य रूपाणि उच्यन्ते। त्वम् अनुभूयसे। अत्र
त्वम् इति कर्मपदम् अस्ति। त्वं यदि कर्तृपदं क्षन्तव्यं कर्मपदं तर्हि कर्तृपदं तत्र अस्माभिः अध्याहर्तुं शक्यं यत्किमपि। तत्र यथा नाम त्वम् अनुभूयसे इति यदि कथयामः तर्हि त्वं त्वया मया त्वं मया चैत्रेण त्वया इत्यपि शक्यते यदि तादृशी विवक्षा अस्ति। त्वया त्वम् अनुभूयसे तथा न स्यात् तत्र त्वच्छब्दस्य एव यदि अन्यः कश्चन वाक्यस्य प्रयोक्ता अस्ति तदा वक्तुं शक्यते। त्वया त्वमेव अनुभूयसे इत्यपि शक्यते। त्वया मया त्वम् अनुभूयसे, अस्माभिः चैत्रेण देवदत्तेन तैः ताभिः वा सर्वैः त्वम् अनुभूयसे इति तृतीयान्ततया श्रूयमाणानि पदानि कर्तृपदानि त्वम् इति तु एकवचने कर्मपदमेव भवति। सम्यक् तस्य अभिहितत्वात् प्रथमैव भवति इति भावः। त्वाम् अनुभूयसे इति न, त्वम् अनुभूयसे इत्येव वयं वक्तुं शक्नुमः। सम्यक्। ततः अग्रे तर्हि द्विवचने कथं? मूले एकवचनस्य एव रूपं दत्तमस्ति। कथं वाक्यप्रयोगः? युवाम् अनुभूयेथे, अनुभूयसे, अनुभूयेथे, अनुभूयध्वे, युवाम् अनुभूयेथे। अत्र युवाम् इति कर्मपदं। मया देवदत्तेन चैत्रेण वा युवाम् अनुभूयेथे। बहुवचने तत्र यूयम् अनुभूयध्वे एवं रूपं भविष्यति। मया रामेण श्यामेन देवदत्तेन तैः सर्वैः ताभिः मातृभिः यूयम् अनुभूयध्वे इति कर्मणि प्रयोगः। अत्र यूयम् इति कर्मपदं भवति प्रथमविभक्तेः बहुवचनान्तम् इति मध्यमपुरुषे वाक्यप्रयोगः दर्शितः मूले। अधुना उत्तमपुरुषस्यापि उदाहरणं कथयति मूले। अहमनुभूये इति। त्वया मया नैव, त्वया चैत्रेण अन्यैः वा अहम् अनुभूये। अत्र अहम् इति कर्मपदं भवति, तत्र प्रथमाविभक्तिः भवति। ततः द्विवचने यदि अत्र पश्यामः तर्हि आवाम् अनुभूयावहे एवं रूपं भविष्यति। बहुवचने च वयम् अनुभूयामहे इति। सम्यक्। अतः प्रकृते लटि उदाहृतम् एकवचने। इतः अग्रे अन्ये अपि लकाराः वर्तन्ते, तेषु अपि रूपाणि अत्र वक्तुं शक्यन्ते। इति तु अस्माभिः लटः रूपाणि उक्तानि। लिटि मूले तत्र साक्षात् अग्रे लुङः एव रूपं दत्तम् अस्ति। लिटि रूपाणि वयं वदामः। तदेव सर्वत्र प्रकृते इदानीं सर्वेषु लकारेषु सर्वेषु पुरुषेषु सर्वेषु च वचनेषु रूपाणि भविष्यन्ति। सम्यक्। तत्र लिटि अनुबभूवे अनुबभूवे अनुबभूवाते अनुबभूविरे अनुबभूविषे अनुबभूवाथे अनुबभूविठे अनुबभूवे अनुबभूविवहे अनुबभूविमहे। समीचीनं। ततः लुटि
अनुभाविता अनुभावितारौ अनुभावितारः अनुभावितासे अनुभावितासाथे अनुभाविताद्वे अनुभाविताहे अनुभावितास्वहे अनुभावितास्महे। ततः चिण्वद्भावाभावपक्षे एतावता अस्माभिः चिण्वद्भावपक्षे इमानि रूपाणि उक्तानि। आरधातुकलकारः चिण्वद्भावविषयकः भवति खलु। अपि च उपदेशे यः अच् तदन्तानां हनादीनां च चिणि एव अङ्गकार्यं वा स्यात् इति उक्तं खलु। अजन्तविषये चर्चा जायमाना एव अस्ति। अतः लुटि चिण्वद्भावाभावपक्षे वृद्धिः न भविष्यति इति सत्यम् इति स्पष्टमेव। अतः रूपाणि वदामः। अनुभविता अनुभवितारौ अनुभवितारः अनुभवितासे अनुभवितासाथे अनुभविताद्वे अनुभविताहे अनुभवितास्वहे अनुभवितास्महे। ततः लृटि चिण्वद्भावपक्षे अनुभाविष्यते अनुभाविष्येते अनुभाविष्यन्ते अनुभाविष्यसे अनुभाविष्येथे अनुभाविष्यद्वे अनुभाविष्ये अनुभाविष्यावहे अनुभाविष्यामहे। ततः चिण्वद्भावाभावपक्षे अनुभविष्यते अनुभविष्येते अनुभविष्यन्ते अनुभविष्यसे अनुभविष्येथे अनुभविष्यद्वे अनुभविष्ये अनुभविष्यावहे अनुभविष्यामहे। प्रतिटकारं रूपाणि यथायथं निर्मातुं शक्यन्ते, नाम वाक्यानि यथायथं वक्तुं शक्यन्ते, प्रयोक्तुं शक्यन्ते। ततः लोटि तत्र अत्र चिण्वद्भावप्रसङ्गः नास्ति, यतोहि आर्धातुलकारविषय एव सः। लोटि अनुभूयताम् अनुभूयेताम् अनुभूयन्ताम् अनुभूयस्व अनुभूयेथाम् अनुभूयध्वम् अनुभूयै अनुभूयावहै अनुभूयामहै। ततः लङि अन्वभूयता अन्वभूयेताम् अन्वभूयन्ता अन्वभूयथाः अन्वभूयेथाम् अन्वभूयध्वम् अन्वभूये अन्वभूयावहि अन्वभूयामहि। विधिलिङि अनुभूयेता अनुभूयेयाताम् अनुभूयेरन् अनुभूयेथाः अनुभूयेयाथाम् अनुभूयेध्वम् अनुभूयेया अनुभूयेवहि अनुभूयेमहि। आशीलिङि आशीलिङि तत्र आदौ चिण्वद्भावपक्षे वृद्ध्यादिकं भवति। अनुभाविशीष्ट अनुभाविशीयास्ताम् अनुभाविशीरन् अनुभाविशीष्ठाः अनुभाविशीयास्थाम् अनुभाविशीढ्वम् अनुभाविशीय अनुभाविशीवहि अनुभाविशीमहि। ततः चिण्वद्भावाभावपक्षे अनुभाविशीष्ट अनुभाविशीयास्ताम् अनुभाविशीरन् अनुभाविशीष्ठाः अनुभाविशीयास्थाम् अनुभाविशीढ्वम् अनुभाविशीय अनुभाविशीवहि अनुभाविशीमहि इति आशीलिङि रूपाणि भवन्ति। इदानीं लुङि मूले एकं रूपं प्रदत्तं दृश्यते। अन्वभावी एवं खलु। रूपाणि वदामः। अन्वभावी अन्वभाविषाताम् अन्वभाविषत अन्वभाविष्ठाः अन्वभाविषाताम् अन्वभाविध्वम् अन्वभाविषि अन्वभाविष्वहि अन्वभावयिष्महि इति चिण्वद्भावपक्षे। चिण्वद्भावाभावपक्षे तु प्रथमपुरुषस्य एकवचने तु व्यत्यासो नास्ति, द्विवचनादिषु व्यत्यासः स्फुटः द्रक्ष्यते। अन्वभावी अन्वभविषाताम् पूर्वं किं निर्मितम् अन्वभाविषाताम्, अत्र अन्वभविषाताम् इत्येव बहुवचने अन्वभविषता, मध्यमपुरुषे अन्वभविष्ठाः अन्वभविषाथाम् अन्वभविध्वम् अन्वभविषि अन्वभविष्वहि अन्वभविष्महि। समीचीनम्। ततः लृङि चिण्वद्भावपक्षे यतः आर्धधातुकलकार एव अयम्। अन्वभाविष्यता अन्वभावयिष्येताम् नैव, पुनः अन्वभाविष्यता अन्वभाविष्येताम् अन्वभाविष्यन्त अन्वभाविष्यथाः अन्वभाविष्येथाम् अन्वभाविष्यध्वम् अन्वभाविष्ये अन्वभाविष्यावहि अन्वभाविष्यामहि।
समीचीनं। ततः चिण्वद्भावाभावपक्षे अन्वभविष्यत अन्वभविष्येताम् अन्वभविष्यन्त अन्वभविष्यथाः अन्वभविष्येथाम् अन्वभविष्यध्वम् अन्वभविष्ये अन्वभविष्यावहि अन्वभविष्यामहि इति इमानि अत्र रूपाणि भवन्ति। मूले अन्वभाविषाताम् अन्वभविषाताम् इति लृणः एकमेकं रूपं दत्तं वर्तते। भवतु इति भूधातोः कर्मणि अस्माभिः व्यवस्था दृष्टा। तत्रापि इतः पूर्वं भावे रूपाणि दृष्टानि, कर्मणि तु द्विवचने बहुवचने सर्वेषु अपि पुरुषेषु च रूपाणि अस्माभिः दृष्टानि। अधुना अग्रे विशिष्टा व्यवस्था का नाम भूधातोः ण्यन्तात् रूपाणि अग्रे उच्यमानानि सन्ति। एवं खलु? तत्र का व्यवस्था, कथं रूपाणि इति सर्वं वयं पश्यामः। तत्र भवति भावयति इति लटि रूपाणि भवन्ति। भावयति इति नाम णिचि लटि रूपाणि भवन्ति। तस्य ण्यन्तस्य भावी इति धातोः तत्र भावे वा कर्मणि वा रूपाणि कथं स्युः इति इदानीं विचारणीयम् अस्ति। अत्र विशेषः अयं स्मर्तव्यः, यः कोऽपि धातुः अकर्मकः स्यान्नाम सः अकर्मकः धातुः ण्यन्ततां प्राप्नोति यदा, तदा सकर्मकः सम्पद्यते। समीचीनं। तस्य सकर्मकत्वं भवति। अतः भावयति, अहं भवामि, अहं देवदत्तं भावयामि। एवं भूधातुः अण्यन्तावस्थायाम् अकर्मकश्चेत् अण्यन्तावस्थायां सकर्मकत्वं प्राप्नोति। एवं यः कोऽपि अकर्मकः धातुः स्यान्नाम सः ण्यन्तावस्थायां सकर्मकतां प्राप्नोति। हेतुमण्णिच् णिचं कथयामि। स्वार्थनिजविषये न उच्यते। स्वार्थनिजविषये तु कदाचित् सः ण्यन्तः धातुः शुद्धः अकर्मकश्चेत् अण्यन्तावस्थायामपि अकर्मक एव स्यात्। हेतुमण्यन्तः चेत् धातुः अकर्मकः सोऽपि सकर्मकः सम्पद्यते। नाम धातुः अकर्मकः यदि सः हेतुमण्यन्तत्वेन प्रयुज्यते यदि, तर्हि तस्य सकर्मकत्वं भवत्येव इति। सम्यक्। आम्। तर्हि ण्यन्तात् कर्मणि एव रूपाणि भविष्यन्ति। हेतुमण्यन्तात् कर्मणि एव रूपाणि भविष्यन्ति। कर्तरि क्षन्तव्यः, तत्र भावे तु रूपाणि न भविष्यन्ति इति। अस्तु, व्याख्याता कथयति। णिलोप इति मूले पश्यन्तु। णिलोपः भाव्यते। व्याख्याता आरम्भात् अत्र कथयन्नस्ति रूपसिद्धिं। किं कथयति? भूधातोः णौ वृद्धौ, णिचि परे वृद्धौ सत्याम्, आवादेशे भू णिच् वृद्धिः भौ इ आवादेशे भाव इ भावि इति ण्यन्तात् कर्मणि लटस्तादेशे यकि णिलोपे इत्यर्थः। नाम लटस्तादेशः भवति णिलोपः। णिलोपः केन? णेरणिटि इत्यनेन। अतः भाव्यते इति एकं रूपं मूले दत्तं वर्तते। अन्यानि रूपाणि वदामः।
भाव्यते भाव्येते भाव्यन्ते भाव्यसे भाव्येथे भाव्यध्वे भाव्ये भाव्यावहे भाव्यामहे इति एवमत्र रूपाणि भवन्ति। व्याख्याता कथयति प्रथमपुरुषैकवचने उत्तमपुरुषैकवचने च रूपं किम्? तत्तु लिटः विषये कथयति। सम्यक् सम्यक्, लिटः विषये कथयति। भावयाञ्चक्रे इत्युक्तम् अस्ति खलु, तद्विषये कथयति। कथयति भावयाञ्चक्रे मूले किमपि नास्ति। भावीति ण्यन्तात् यथा पूर्वं ण्यन्तेषु रूपाणि अस्माभिः उक्तानि सन्ति तद्वदेव अत्रापि वर्तन्ते। कामयां चक्र इत्यादीनि यथा साधितानि कमेर्णिङ् इत्यादिषु भ्वादिषु तद्वदेव रूपाणि अत्र लिटि तत्र क्रीङ्लिटि रूपाणि वदामः। भावयाञ्चक्रे भावयाञ्चक्राते भावयाञ्चक्रिरे भावयाञ्चक्रिषे भावयाञ्चक्राथे भावयाञ्चक्रिढ्वे भावयाञ्चक्रे भावयाञ्चक्रिवहे भावयाञ्चक्रिमहे। समीचीनं। ततः भुवि लिटि अत्र अनुप्रयुक्तात् भूधातोः तङेव न तु परस्मैपदप्रत्ययः। कुतः? कर्मप्रयोगः, कर्मणि अत्र लकारः वर्तते, अतः भावकर्मणोः इति तङेव भविष्यति। अतः तत्र भावयां बभूवे भावयां बभूवाते भावयां बभूविरे भावयां बभूविषे भावयां बभूवाथे भावयां बभूविड्वे भावयां बभूवे भावयां बभूविवहे भावयां बभूविमहे इति इमानि अत्र रूपाणि भवन्ति। असधातोः अनुप्रयोगे अपि तथैव। यतः कर्मणि लकारः इति कृत्वा भावकर्मणोः इत्यनेन तङेव आत्मनेपदप्रत्ययः एव। अतः भावयामासे भावयामासाते भावयामासिरे भावयामासिषे भावयामासाथे भावयामासिड्वे भावयामासे भावयामासिवहे भावयामासिमहे इति इमानि अत्र रूपाणि ज्ञातव्यानि। ततः भावयामासे इत्यत्र कश्चन विशेषः उच्यमानः वर्तते। व्याख्याता कथयति प्रथमपुरुषैकवचने उत्तमपुरुषैकवचने च रूपमाम् एतदुक्तम् इहेति। मूले पश्यन्तु, इहत शब्दस्य एष नाम इह इति क्व तदुच्यते व्याख्यात्रा। भावयामासे इत्यत्र व्याख्यातारम् एव पश्यामः। प्रथमैकवचनतशब्दस्य लिटस्तझयोरेषिरेचिति एषादेशे उत्तमपुरुषैकवचनस्य इटश्च टित आत्मनेपदानाण्डेरे इत्येत्वे कृते भावयामास ए इति स्थिते ह एति सूत्रं पठितं खलु पूर्वम्। इति सकारस्य हकारः न भवति, प्राप्तो न भवति इत्यर्थः। भविता हे इत्यादिषु यथा हकारः क्रियते स्म तद्वदत्र न भवति इति। कुत इत्यत आह नाम किमर्थं न भवति इति कथयति। तासीति मूले पश्यन्तु। तत्र तशब्दस्य एषि इटः एत्वे च कृते ह एति इति हत्तुन्नः। कुत तासि साहचर्यात् अस्तेरपि व्यतिहे इत्यादौ सार्वधातुके एव ह एति इति हत्वप्रवृत्तेरित्याहुः। सम्यक् इति विशिष्टः सिद्धान्तः। कथम् अवगन्तव्यः पश्यन्तु व्याख्यातः। हयेति इत्यत्र तासस्त्योरिति अनुवर्तते। कस्मादनुवर्तते? तत्र तासस्त्योर्लोपः इत्येतस्मादनुवर्तते। कथयति तत्र एधिता हे इत्यादौ तासेः सस्य सार्वधातुके एव एति परे हकारः इति निर्विवादं। तत्र तु विवादः एव नास्ति। तथाविध तासि साहचर्यात्
अस्तेरपि सकारस्य व्यतिहे इत्यादौ सार्वधातुके एव प्रवृत्तिः, नाम असधातोः अपि यदा सार्वधातुलकारः परतः भवति तदैव सकारस्य हत्वम्, आर्धातुलकारे तु इदं हत्वं न भवति इति भावः कथयति। अतो भावयामासे इत्यत्र नास्तेः न अस्तेः सकारस्य हकारः, कुतः? एकारस्य आर्धधातुकत्वात् इत्यर्थः। एकारः कस्य स्थाने विहितः? लिटः स्थाने विहितः। लिटः आर्धधातुकत्वं केन भवति? लिट् च इत्यनेन भवति। तत् सर्वं पठितमस्ति। अतः आर्धधातुलकारत्वात् आर्धधातुलकारे सकारस्य हकारः न भवति। एवं खलु, सार्वधातुकलकारे एव भवति इति भावः। सम्यक्। अतः तत्र भावया मासे इत्येव प्रयोगः, न तु भावया माहे इति प्रयोगः इति भावः। समीचीनम्। इति लिट् लकारः भवति। येनाग्रे लुटि रूपमुच्यते, भाविता इति। तत्र मूले इदमपि उक्तं, चिण्वद्दिटः आभीयत्वेन असिद्धत्वान् निलोपः। चिण्वद्दिट् इति यः अत्र भवति, चिण्वद्भावद्वारा इट् यः आगतः भवति तस्य आभीयत्वेन, नाम पूर्वत्र असिद्धम् इत्यनेन असिद्धत्वं भवति इति कृत्वा णेरणिटि इत्येतस्य कृते अवकाशः लभ्यते। अनिडादिः आर्धधातुकपरकत्वं लभ्यते इति कृत्वा णेरणिटि इत्यस्य प्रवृत्त्या णेः लोपः भवति। एवं खलु व्याख्यातः कथयति। ण्यन्तात् भाविता इति स्थिते, मूलात् बोधयन्नस्ति व्याख्यातः। ण्यन्तात् भाविता इति स्थिते परत्वाद् वलादिलक्षणम् इटं बाधित्वा चिण्वत् इति तस्य आभीयत्वेन असिद्धत्वात् अनिटीति निषेधः भावान् निलोपे भावितेति रूपम्। अतएव चिण्वदिट इड्विधौ उपदेशे यः अच् इत्येव व्याख्यातम्। उपदेशे यः अच्, न तु उपदेशे अजन्तस्य इति। उपदेशे अजन्तस्य इति नोच्यते। उपदेशे अजन्तस्य इति यदि उच्येत तर्हि किं स्यात् कथयति। तथा सति निजन्तस्य उपदेशाभावान् न स्यात् इति भावः। भावी इत्येतस्य तु उपदेशः न कृतः वर्तते खलु। आम्, उपदेशभूतः यः अच् वर्तते, णिज्रूपः अच्, णिचः इ यः अवशिष्यते, स तु उपदेशः अस्ति एव खलु। एवं खलु। अतः अत्र चिण्वद्भावाय समस्या नास्ति। कथयति, वलादिलक्षणे इति कृते तु तस्य अनाभीयत्वेन असिद्धत्वाभावात् अनिटिति निषेधात् णिलोपाभावे णेर् गुणायादेशयोः कृतयोः भावयिता इति रूपमिति मत्वा आह पक्षे भावयितेति। एवं खलु। वलादिलक्षणः इट् यदा क्रियते तस्मिन् पक्षे आभीयत्वेन असिद्धत्वात्, आभीयत्वेन असिद्धत्वं भवति। अनिटिति निषेधात् णिलोपाभावे। एवं खलु। णेर् गुणायादेशयोः कृतयोः भावयिता इति रूपं सिद्धं भवति। तदेव मम भ्रमः जातः। यत् आर्धधातुकसेट्वलादि इति तु आभीयत्वं नास्ति खलु, तथा नास्ति, परन्तु व्याख्यायां मया सम्यक् न पठितम्। अनाभीयत्वेन इत्युक्तं। वलादिलक्षणे इति कृते तु तस्य आभीयत्वेन असिद्धत्वाभावात्, असिद्धत्वात् नास्ति, असिद्धत्वाभावः, असिद्धत्वं न भवति, सः इट् तत्र अस्ति एव। अनिटीति निषेधात् असिद्धत्वाभावात्, नाम असिद्धत्वं तस्य न भवति। वलादिलक्षणे इति एवं खलु उक्तं, चिणुद्भावः नास्ति, अतः भावी ता इति अस्ति, इडागमः भावी ईता इति भवति।
एवं खलु किमुच्यते वराजलक्षणे इति कृते तु तस्य अनाभियत्वं सत्यम् आभियत्वं नास्ति असिद्धत्वाभावात् असिद्धत्वं न भवति अनिटिति निषेधात् अनिडादौ आर्धातुके परेणेः लोपः भवति अनिटीति निषेधान्निलोपाभावे नाम णेः लोपः न भवति अत्र सत्यं सत्यम् इति भवति इति न प्रतिपाद्यमानमस्ति न भवति इति यतः अनिडादिः आर्धातुकं परतः अपेक्षितम् अत्र तु सेट् आर्धातुकं परतः अस्ति खलु णेः गुणायादेशयोः तर्हि णिचः गुणः भवति आयादेशः भवति अर्थात् भावे ईता अयादेशः भावयिता कृतयोः भावयिते इति रूपमिति मत्वाः पक्षे भावयिता इति चिण्वदिटः तु आभियत्वेन असिद्धत्वान् निलोपः भवत्येव तस्मिन् पक्षे तु भाविता इति रूपं चिण्वद्भावपक्षे भाविता चिण्वद्भावाभावपक्षे भावयिता इति रूपं भवति इति अग्रे अपि यत्र यत्र चिण्वद्भावचर्चा भविष्यति तत्र तत्र अस्माभिः स्मर्तव्यम् अण्यन्ते अन्यत्र सम्यक् इति द्विविधानि अत्र रूपाणि भवन्ति अतः आदौ अत्र चिण्वद्भावपक्षे रूपाणि वदामः भाविता भावितारौ भावितारः भावितासे भावितासाथे भाविताद्वे भाविताहे भावितास्वहे भावितास्महे चिण्वद्भावपक्षे भावयिता भावयितारौ भावयितारः भावयितासे भावयितासाथे भावयिताद्वे भावयिताहे भावयितास्वहे भावयितास्महे एवं खलु ततः तत्र अग्रे व्याख्यात्रादु रूपाणि नोच्यमानानि सन्ति मूले सन्ति दृढादिषु रूपाणि प्रदत्तानि तानि अपि वयं सकृत् अत्र पठामः तत्र लृटि भाविष्यते इति चिणोद्भावपक्षरूपं प्रदत्तं वर्तते भाविष्यते नाम सर्वे विचाराः लुटीव अत्रापि ज्ञेयाः भाविष्यते भाविष्येते भाविष्यन्ते भाविष्यसे भाविष्येथे भाविष्यद्वे भाविष्ये भाविष्यावहे भाविष्यामहे सम्यक् तदभावपक्षे नाम चिण्वद्भावाभावपक्षे गुणः इत्यादिकं सर्वं भविष्यति णेरनिटिति न प्रवर्त्स्यति इति भावः भावयिष्यते भावयिष्येते भावयिष्यन्ते भावयिष्यसे भावयिष्येथे भावयिष्यद्वे भावयिष्ये भावयिष्यावहे भावयिष्यामहे समीचीनम् ततः अग्रे लोट्लकारः भवति तत्र तु चिणोद्भावप्रसङ्गः एव नास्ति रूपाणि वदामः भाव्यतां भाव्येतां भाव्यन्तां भाव्यस्व भाव्येतां भाव्यध्वं भाव्यै भाव्यावहै भाव्यामहै सम्यक् लङि अभाव्यता अभाव्येताम् अभाव्यन्त अभाव्यथाः अभाव्येथाम् अभाव्यध्वम् अभाव्ये अभाव्यावहि अभाव्यामहि इमानि रूपाणि लङि भवन्ति विधिलिङि भाव्येता भाव्येयातां भाव्येरन् भाव्येथाः भाव्येयाथां भाव्येध्वम् भाव्येय भाव्येवहि भाव्येमहि समीचीनम् आशीलिङि चिण्वद्भावप्रसङ्गः अस्ति अतः चिण्वद्भावपक्षे चिण्वत् इटः आभियत्वेन सिद्धत्वान् निलोपादिकं सर्वं द्रष्टव्यम् अतः रूपाणि भवन्ति भाविशीष्ट भाविशीयास्तां भाविशीरन् भाविशीष्ठाः भाविशीयास्थां भाविशीध्वं भाविशीय भाविशीवहि भाविष्यीमहि चिण्वद्भावाभावपक्षे
भावयिषीष्टभावयिषीयास्तां भावयिषीरन् भावयिषीष्ठाः भावयिषीयास्थां भावयिषीढ्वं भावयिषीय भावयिषीवहि भावयिषीमहि इति इमानि रूपाणि भवन्ति। ततः लुङि चिण्वद्भावपक्षे अभावी अभाविषाताम् अभाविषत अभाविष्ठाः अभाविषाथाम् अभाविढ्वम् अभाविषि अभाविष्वहि अभाविष्महि। चिण्वद्भावाभावपक्षे अभावी अभावयिषाताम् अभावयिषत अभावयिष्ठाः अभावयिषाथाम् अभावयिढ्वम् अभावयिषि अभावयिष्वहि अभावयिष्महि। सम्यक्। ततः लृङि चिण्वद्भावपक्षे अभाविष्यत अभाविष्येताम् अभाविष्यन्त अभाविष्यथाः अभाविष्येथाम् अभाविष्यध्वम् अभाविष्ये अभाविष्यावहि अभाविष्यामहि। ततः लृङि अभावयिष्यत क्षन्तव्य लृङि चिण्वद्भावाभावपक्षे अभावयिष्यत अभावयिष्येताम् अभावयिष्यन्त अभावयिष्यथाः अभावयिष्येथाम् अभावयिष्यध्वम् अभावयिष्ये अभावयिष्यावहि अभावयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। ततः अग्रे पश्यामः। एतद् भूधातोः ण्यन्तात् कर्मणि रूपाणि अस्माभिः दृष्टानि। सम्यक्। इदानीं सन्नन्तात् अस्माभिः रूपाणि द्रष्टव्यानि भवन्ति। सनि णिचीव नास्ति। सनि यदि मूलधातुः अकर्मकः अस्ति तर्हि सन्नन्तः धातुरपि अकर्मक एव भवति। यदि मूलधातुः सकर्मकः अस्ति तर्हि सन्नन्तः धातुरपि सकर्मक एव भवति। समीचीनम्। एवं तर्हि भूधातुः अकर्मकः अस्ति, अतः अस्य सन्नन्तानि रूपाणि भावे एव भविष्यन्ति। उपसर्गः यदि योजितः तदा तु सकर्मकत्वं जायते, तदा तु कर्मणि अपि रूपाणि भवेयुः। समीचीनम्। इदानीं पश्यामः किं व्याख्याता कथम् आरभते विषयम् इति पश्यामः। कथयति अथ सन्नन्तात् भूधातोः भावलकारे उदाहरति एवं भावे उदाह्रियते। किं मूले पश्यामश्चेत् बुभूष्यते बुभूषति इति अस्माभिः सन्नन्तः साध्यते खलु। सन्नन्तात् भावे अयं प्रयोगः वर्तते। अहं बुभूषामि अथवा सः बुभूषति। भावे चेत् तेन मया त्वया सर्वैः वा बुभूष्यते इत्येव प्रयोगः भवति। समीचीनं। व्याख्याता कथयति यकि सनो अकारस्य नाम बुभूषा इति खलु सन्नन्तः धातुः भवति। सन्नन्ते अस्माभिः साधितः धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन सन् भवति। यकि सनः अकारस्य अतोलोपः इति लोपः, अतोलोपः इत्यनेन लोपः भवति इति भावः। तर्हि का स्थितिः जायते? बुभूषय बुभूष्य एवं खलु इति भवति। तं तु भवत्येव, ततः एत्वं भवति बुभूष्यते इति एकमेव रूपं भावे। सम्यक्। इति लटि लिटि बुभूषां चक्रे
इति रूपं प्रदत्तं वर्तते। अत्रापि प्रथमपुरुषस्य एकवचनमेव भविष्यति। भुवः अनुप्रयोगे बुभूषां बभूवे, एकवचनमेव प्रथमपुरुषस्य यथा भावे प्रयोगः एषः। असिलिटि बुभूषामासे इति इत्येव प्रयोगः, एकवचने एव प्रयोगः, यतः भावे प्रयोगः अस्ति। लुटिरूपं प्रदत्तं बुभूषिता, अत्र यकः प्रसङ्गः नास्ति। बुभूष इति सन्नन्तात् तासि बुभूषिता इति रूपं भवति। लृटः एकं रूपं दत्तमस्ति मूले, बुभूषिष्यते, स्य भवति, अत्रापि यकः प्रसङ्गः नास्ति। एवं खलु। ततः आम्, अग्रे बुभूषिष्यते एतदनन्तरं लकारः भवति लोट्। तत्र किं क्रियापदं, बुभूष्यताम् इति। लङि अबुभूष्यता, विधिलिङि बुभूष्येत इति रूपाणि अत्र भवन्ति। सम्यक्। परन्तु किमत्र चिण्वद्भावविषयः अस्ति वा सन्नन्तात्? अस्ति चेत् रूपेषु भेदः तु अस्माभिः यः कोऽपि न दृष्टः इति चेत् तदर्थम् एकवारं सूत्रार्थः अत्र पुनः विचारणीयः। किमुच्यते, उपदेशे यः अच् तदन्तानां हनादीनां च, सम्यक्, चिणि इव अङ्गकार्यं वा स्यात्। सनः अकारः अपि उपदेशे उपदेशभूतः एव खलु। स्यादिषु भावकर्मणोः गम्यमानयोः स्यादीनाम् इडागमश्च इत्युक्तम्। तर्हि तत्र लटि तु अयं विषयः नास्ति, आर्धातुकलकारविषयः एव अस्ति। तर्हि लिटि अस्माभिः अत्र प्रयोगः साधितः। बुभूषां चक्रे, भूष आं चक्रे, अत्रापि अतोलोपः इत्यनेन अकारलोपः जातः। तथा चेत् अजन्तत्वमेव न लभ्यते कृत्वा चिणुद्भावप्रसङ्गः अत्र न प्रवर्तते इति भाति। बुभूषां चक्रे वनव बुभूषिता, बुभूषयिता, अत्रापि तदेव, नाम अलोपः स्यादिति भाति। बुभूष चिण्वद्भावपक्षे बुभूषिता इत्येव भवति खलु। चिण्वद्भावपक्षे अपि वलादिलक्षणः इट् भवति, अतः तस्मिन् पक्षे अपि बुभूषिता इत्येव भवति। समानं रूपमेव। आम्, रूपेषु भेदः नास्ति। सत्यं सत्यं। सम्यक्। लुटि लृटि अपि तथैव खलु। पक्षद्वये अपि बुभूषिष्यते इति भवति, पक्षे वलादिलक्षण इट् भवति। एवं चेत् चिणवद्भावपक्षे तु अतोलोपः इत्यनेन अकारलोपः भवत्येव। तद् अकारलोपकारणात् प्रकृते चिणवद्भावस्य फलं न श्रूयमाणम् अस्ति। क्व लिटि लुटि लृटि च इति स्मर्तव्यः विषयः। चिणवद्भावः अस्ति, अत्रापि अस्ति, नूनम् अस्ति। यतः सनः अकारः यः वर्तते सः उपदेशत्वं भजते एव। एवं खलु। अपि च तदन्तत्वं बुभूष इति सन्नन्तस्य वर्तते एव, नाम अकारान्तता अस्य वर्तते एव। समीचीनम्। तदेव व्याख्यातः कथयति, चिण्वदिति वलादिलक्षणे इति च रूपं तुल्यं, तुल्यानि रूपाणि अत्र वर्तन्ते।
सम्यक्। इति तु अस्माभिः लोटि रूपाणि उक्तानि, नैव लृटि रूपाणि उक्तानि। ततः परम् अग्रे सन्नन्तात् अग्रे अपि लकाराः सन्ति खलु। आशीर्लिङ्गि बुभूषिशीष्ट इति रूपम् अत्र मूले प्रदत्तं वा नैव, बुभूषिष्यते एतावत्पर्यन्तमेव दत्तमस्ति। आशीर्लिङ्गि कथं बुभूषिशीष्ट, सम्यक्। लुङि अबुभूषि तावदेव, लृङि अबुभूषिष्यता इति च रूपं भवति। एकवचने एव रूपं भवति, द्वित्वं बहुत्वं वा च अत्र नास्ति इति सन्नन्तात् भावे प्रयोगः अत्र दर्शितः। अधुना अग्रे ञङन्तात् भावलकारे उदाहरणं प्रस्तौष्यते। तदेव व्याख्याता कथयन्नस्ति। अथ ञङन्तात् भूधातोः भावलकारे उदाहरति, एवं खलु। किमस्ति तत्र रूपं? बोभूयते इत्यस्ति। ननु ञङन्तात्, यङ् प्रत्ययोपि अस्माभिः पठितः एव अस्ति पूर्वं, सम्यक्। बोभूयते अत्रापि भावे अस्ति इति कृत्वा लटि प्रथमपुरुषस्य एकवचनमेव सर्वस्मिन्नपि लकारे, लटि अपि अन्येषु अपि लकारेषु ज्ञेयम् इति भावः। बोभूयते तर्हि ञङन्तः धातुः कः अस्ति? बोभूया इत्यस्ति खलु, पूर्वं पठितः खलु। धातोः हलादेः क्रियासमविहारे यङ्, एवं खलु। कथं यकि अर्थात् बोभूय या, एवं खलु। तत्प्रत्ययस्तु भवति एव भावकर्मणः इत्यनेन। ञो अकारस्य बोभूय, यत्र यकारोत्तरवर्ती यः अकारः वर्तते, पूर्वद अतो लोपः, नाम अतो लोपः इत्यनेन अकारस्य लोपः भवति। तर्हि बोभूय य कथयति द्व्यकारकं रूपं, यकारद्वयसमन्वितम् अत्र इदं रूपं भवति इति भावः, सम्यक्। बोभूयते कथयति अग्रे मूले एकमेव रूपं दत्तमस्ति। अन्येषु लकारेषु अपि अत्र रूपाणि ज्ञातव्यानि खलु। लिटि बोभूयां चक्रे, अत्र तु यक् न भवति खलु। भुविलिटि बोभूयां बभूवे, असिलिटि बोभूयामासे, लुटि बोभूयिता, लृटि बोभूयिष्यते, सम्यक्। लोटि पुनः यक् आगमिष्यति, अतः लकारद्वयस्य अत्र श्रवणं ज्ञेयं। बोभूयतां, सम्यक्। लङि अबोभूयता, सार्वधातुलकारः अस्ति। यकः एकः यकारः भवति, यङः अपरः यकारः भवति। लोपव्योर्वलि इत्यनेन प्रथमयकारस्य लोपस्तु शङ्क्यः अलोपस्य स्थानिवत्वात्, सम्यक्। विधिलिङि अपि यकारद्वयस्य श्रवणं। बोभूयेत, त्वया मया चैत्रेण देवदत्तेन सर्वैः वा बोभूयेत। आशीर्लिङि बोभूयिशीष्ट, लुङि अबोभूयि, सम्यक्। लृङि अबोभूयिष्यत, सम्यक्। प्रक्रिया अत्र सरलैव इति कृत्वा व्याख्यात्रा एकमेव यङन्तं रूपं प्रकृते प्रदत्तं, नाम भावे यङन्तं रूपम् एकमेव दत्तम्। अन्यानि रूपाणि सरलानि एव इति कृत्वा न प्रदत्तानि इति भावः। समीचीनम्। इदानीम् अग्रे कथयति व्याख्या। यङ् लुङन्तात् बोभूयते इति एकयकाररूपम्। यङ् लुङन्तात् तु बोभूयते इत्येव यङ् लुक् व्यवस्था अपि पठिता अस्माभिः। अत्र यः यक् या श्रूयते सः या यकः यः वर्तते, यः शब्दः यः श्रूयते। ततः लिटि एकं रूपं दत्तमस्ति। बो भवान् चक्रे,
सम्यक्। लुटि चिण्वद्भावपक्षे बो भाविता, चिण्वद्भावाभावपक्षे यङ् लुकि बो भविता इति रूपं प्रदत्तं वर्तते। सम्यक्। इति लुटि। अग्रे रूपाणि न दत्तानि सन्ति, तानि अस्माभिः स्वयं ज्ञेयानि। ततः आम्, लृटि चिण्वद्भावपक्षे बो भाविष्यते, चिण्वद्भावाभावपक्षे बो भविष्यते। लोटि बो भूयतां, तावदेव। चिण्वद्भावप्रसङ्गः एव नास्ति, यतः नायम् आर्धातुकलकारः। अस्तु। लङि अपि एकमेव रूपम्, अबो भूयत। विधिलिङि बो भूयेत। आशीर्लिङि चिण्वद्भावपक्षे बो भाविशिष्ट, चिण्वद्भावाभावपक्षे बो भविशिष्ट। लिङि अबो भावी, चिण्वद्भावपक्षो वा तदभावाभावपक्षो वा, तदभावपक्षो वा। लृङि चिण्वद्भावपक्षे अबो भाविष्यत, चिण्वद्भावाभावपक्षे अबो भविष्यत इति यङ्नुवन्तात् भूधातोः इमानि रूपाणि अत्र ज्ञेयानि। समीचीनम्। व्याख्याता कथयति अग्रे। ष्टुञ् धातोः सकर्मकः धातुः स्वीक्रियते। ष्टुञ् स्तुतौ इति सकर्मकः धातुः वर्तते खलु, देवं स्तौति, एवं खलु। सकर्मक एव किल। एवम् आदादिकः अयं ष्टुञ् सकर्मकः एव। तदेव अतएव कथयति व्याख्याता कर्मलकारे, ष्टुञ् धातोः कर्मलकारे यकि तस्य आर्धधातुकत्वात्, यकः तु आर्धधातुकत्वं भवति खलु, अतो दीर्घो ञञ् इति अप्राप्तावाः अकृतसारव इति मूलप्रश्ने अकृतसारधातुकयोः दीर्घः इति दीर्घः स्तूयते विष्णुः इति। सम्यक्। स्तूयत इत्यवस्थायाम् अत्र दीर्घः भवति इति भावात् स्तूयते विष्णुः इति रूपम् अत्र भवति। समीचीनम्। स्तूयते, स्तूयेते, स्तूयन्ते, स्तूयसे, स्तूयेथे, स्तूयध्वे, स्तूये, स्तूयावहे, स्तूयामहे इति इमानि अत्र रूपाणि ज्ञातव्यानि। सम्यक्। इति लटि रूपाणि भवन्ति। ततः अग्रे लिट् लकारः भवति। तत्र तुष्टुवे इति कथयति मूले, एवं खलु। यतः अयन्तु नाम अत्र आमः आम् प्रत्ययः न सम्भवति, योग्यता नास्ति, निमित्तानि न सन्ति। अतः तुष्टुवे, तुष्टुवाते, तुष्टुविरे, तुष्टुविषे, तुष्टुवाथे, तुष्टुविड्ढे, तुष्टुवे, तुष्टुविवहे, तुष्टुविमहे इति लिटि रूपाणि अत्र ज्ञेयानि। अग्रे लुटि रूपद्वयं मूले प्रदत्तं वर्तते। स्थाविता, स्तोता। कथयति व्याख्या चिन्वदिडभावपक्षे अनिट्कत्वान् नेट् क्व स्तोता इत्येतस्य कृते वदन्नस्ति। चिण्वद्भावपक्षे तत्र स्थाविता, स्थावितारौ, स्थावितारः, स्थावितासि, स्थावितास्थः, स्थावितास्थः, स्थावितास्मि, स्थावितास्वः, स्थावितास्मः। चिण्वद्भावाभावपक्षे स्तोता, स्तोतारौ, स्तोतारः, स्तोतासि, स्तोतास्थः, स्तोतास्थ, स्तोतास्मि, स्तोतास्वः, स्तोतास्मः इमानि रूपाणि भवन्ति। लृटः एकमेकं रूपं प्रदत्तमस्ति मूले। चिण्वद्भावपक्षे स्थाविष्यते, चिण्वद्भावाभावपक्षे स्तोष्यते। चिण्वद्भावपक्षे वदामः स्थाविष्यते, स्थाविष्येते, स्थाविष्यन्ते, स्थाविष्यसे, स्थाविष्येथे, स्थाविष्यध्वे, स्थाविष्ये, स्थाविष्यावहे, स्थाविष्यामहे। सम्यक्। ततः चिण्वद्भावाभावपक्षे स्तोष्यते, स्तोष्येते, स्तोष्यन्ते, स्तोष्यसे, स्तोष्येथे, स्तोष्यध्वे, स्तोष्ये, स्तोष्यावहे, स्तोष्यामहे इति लृटि रूपाणि भवन्ति। अस्य
लुट आरभ्य रूपाणि यानि भवन्ति तानि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते भावकर्मतिङ्प्रकरणस्यास्य अयं तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।